హరే కృష్ణాండి శ్రీమన్నారాయణీయము ఏడవ దశకము హిరణ్య గర్భోత్పత్తి ఒకటవ రాగం దేవ చతుర్దశాత్మక జగత్ जातोऽसि दाता स्वयं यं शं संति त्रैलोक्यजीवात्मकम् यो भूस्वीतरजो विकारविकसन् नानाशिश्रुक्ष रसः कृष्ण सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्यविश्वविषयं चिन्ता वान् त्वं जगतां पतेतपतपेत् एवं हि वै हायसीं पाणिमेन मशिश्रवः श्रुतिसुखां पूर्वं सपप्रेरणां कृष्णा कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दीक्षुद्वीक्ष किमप्यनेक्षितवता वाक्यार्थमुत्पश्यत दिव्यं वर्षसहस्रमात्त तपसा तेन त्वमाराधितः तस्मै दर्शितवानपि स्वनिलयं वैकुण्ठमेकाद्भुतं कृष्ण माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखाः भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमः प्रकाशात्मके, तत्ते दामविभावितं विजयते वैकुण्ठरूपं विभो कृष्णा यस्मिन्नाम चतुर्भुजहरिमणि श्याम वदा तत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्तथाविधोन्नतपदाः दिव्यदिव्या जनाः तत्तेदामनिरस्तसर्वशमलं वैकुण्ठरूपं जयेत् न ना कृष्णा नानादिव्यवधूजवैरविवृता विद्युल्यतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योदिताशान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे कृष्णा तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकात्

छायारुणं कारणं विश्वेषां तव रूपमैक्षतविधिः तत्थे विभो भातु मे कृष्णा कालाम्भोधकलाय कोमलरुचां चक्रेण चक्रं दिशाम् आवृण्वानमदारमन्दहसिता स्यन्दप्रसन्नाननम् ारिपङ्कजधरा श्रीमद्भुजमण्डलं स्रष्टु सुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् कृष्णा दृष्ट्वा शं संभृतसम्भ्रमः कमलभूः त्वत्पादपातो रुहे हर्षवेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् चानास्येव मनीषितं मम विभो ज्ञानं तदापादया द्वैतद्वैतभवत्स्वरूपपरमेत् या चष्ट तं त्वां भजे कृष्णा आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते भाषगिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं स्वमुदैरः स भगवन् उल्लासयोल्लघतां कृष्ण हिरण्यगर्भोत्पत्यनु एडवदस्कं समाप्तं द्वितीयस्कन्दपरिच्छेदं समाप्तमु हरे कृष्ण